दिवीये दिवि दिविये ये दिवियेषां येषां दिविये ये दिवियेषां दिवि दिविजेषामन्नमन्नं येषां दिवि दिविजेषामन्नं येषामन्नमन्नं येषामन्नं वातो वातोऽन्नं येषामन्नं वातोऽन्नमन्नं वातो वर्षं वातोऽन्नमन्नं वातो वर्षं वातो वर्षमिषवो वर्षं वातो वर्षमिषवः वर्षमिषवस्तेभ्यस्तेभ्य इषवो वर्षमिषवस्तेभ्यस्तेभ्य इषवर्षवस्तेभ्यो दशदशतेभ्य इषवर्षवस्तेभ्यो दशतेभ्यो दश प्राचीर्दशतेभ्यस्तेभ्यो दश प्राचीर्दशदश प्राचीर्दश दक्षिणादश प्राचीर्दश दक्षिणा दक्षिणादश दक्षिणादश प्रतीचेर्दश दक्षिणादश ऊर्ध्वास्तेभ्य ऊर्ध्वास्तेभ्यो नमो नमस्तेभ्य ऊर्ध्वास्तेभ्यो नमः नमो नमस्तेभ्यो नमस्ते ते नमस्तेभ्यो नमस्ते ते नमो नमस्ते नो नस्ते नमो नमस्ते नः नस्ते ते नो मृडयन्तु नस्ते ते नो मृडयन्तु